भवति आपो वा अग्नेराजतनम् आजतनवान् भवति य एवं वेद योपामाजतनं वेद आजतनवान् भवति वायुर्वा अपामाजतनम् आजतनवान् भवति यो वायोराजतनं वेद आजतनवान् भवति आपो वै वायोराजतनम् आजतनवान् भवति य एवं वेद योपामाजतनं वेद आजतनवान् भवति असो वै तपन्नपामाजतनम् आजतनवान् भवति यो मुष्यतपत आजतनं वेद आजतनवान् भवति आपो वा अमुष्यतपत आजतनम् आजतनवान् भवति य एवं वेद योपामाजतनं वेद आजतनवान् भवति चन्द्रमा वा अपामाजतनम् आजतनवान् भवति यश्चन्द्रमस आजतनं वेद आजतनवान् भवति आपो वै चन्द्रमस आजतनम् आजतनवान् भवति य एवं वेद योपामाजतनं वेद आजतनवान् भवति नक्षत्राणि वा अपामाजतनम् आजतनवान् भवति यो नक्षत्राणाम् आजतनं वेद आजतनवान् भवति आपो वै नक्षत्राणाम् आजतनम् आजतनवान् भवति य एवं वेद योपामाजतनं वेद आजतनवान् भवति।